ध्यानम् अरुणां करुणातरङ्गताक्षी धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीं। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षेतेष्वसुरेश्वरः। ततः कोपपराधीनचेतसाः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुर्शीतिर्नियान्तु स्वबलैर्वृताः। कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि ध्रौमाणं निर्गच्छन्तु ममाज्ञया। कालकादौर्हृदा मौर्वाः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञाय त्वरिता मम। इत्याज्ञाप्यासुरापतिः शुम्भो भैरवशासनः निर्जगामा महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वन्यैः पूरयामास धरणीगगनान्तरम्। ततः सिंहो महानादमति कृतवान् नृपा घण्टास्वानेन तान् नादनम्बिका चोपबृंहयत्। धनुर्जाया सिंहघण्टानां नादपूरितदिग्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना। तं निनादमुपसृत्य दैत्यसैन्यैः चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन् अन्तरे भूप विनाशाय सुरद्विषां भवाय मरसिंहनामति वीर्यबलान्विताः। ब्रह्मेश गुहविष्णूनां तदेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपै चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनं त्वद्देव हि त्वच्छक्ति असुरान् योद्धुमायमौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयातब्रह्मणः शक्तिब्रह्मणीत्याभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशङ्खर खड्गहस्ताभ्युपाययौ। यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्यययौ तत्र वाराहीं बिभ्रतीतनुम्। नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्त
युक्ता नक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृत्तस्थाभिरीशानो देवाशक्तिभिः हन्यन्ताम् असुराः शीघ्रं मम प्रीत्याः चण्डिकाम् ततो देवी शरीरात्तु विनिष्क्रान्ताति भीषणा चण्डिकाशक्तिरत्युग्रा शिवशता निनादिनी सा चाह धूम्रजटिलम् ईशानम् अपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनुशुम्भयोः ब्रूहि शुम्भं नुशुम्भं च दानवावति गर्वितौ ये चान्ये दानवस्तत्र युद्धया समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छधा बालावलेपा तथा चेदोद्भवन्तो युद्धकाङ्क्षिणः तथा गच्छत तृप्यन्तु मच्छीवाः पिसितेनवः यतो नियुक्तो दैत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् स्ततः साक्षातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाक्षान्तं महासुराः अमर्षपूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सर्वशक्त्या वृष्टिभिः ववर्षुरुद्धातामर्षः स्तां देवी ममरारयः सा च तान् प्रहितान् बाणानुं शूलशक्ति परस्वधान् चिच्छेदलीलया धात्मा तदन्मुक्तेर्महेषुभिः तस्याग्रतस्तथा काली शूलपाता विदारितान् खट्वाङ्गपोदितान् चारीन् कुर्वन्ति विचरस्तथा कमण्डलू जलाक्षेपा हतवीर्यान् हतौजसः ब्रह्मणी चाकरोच्छत्रून्येन येन स्मा धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याज्ञा घनकौमारी तथा शत्यातिकोपना ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रहर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्रागक्षतवक्षसः वाराहमूर्त्या न्यपतं चक्रेण च विदारिताः नखैर्विदारिताञ्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्याभिदूषिताः पेतुः पृथ्व्यां पतितां स्थां च खाताधा सा तथा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्सूर्ध्ववारी सैनिकाः पलायनपरां दृष्ट्वा दैत्यान् मातृगणार्धितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पततस् यस्य
शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणो महासुरः युयुधे स गदापाणिः इन्द्रशक्त्या महासुरः ततसैचन्द्री स्ववज्रेण रक्तबीजामताडयत् कुलुसेना हतस्यासु बहुशुस्राव शोणितं समुत्तस्तुतस्थो योधास्तद्रापास्तत्पराक्रमाः एवन्तः पतिता तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाताः सद्वीर्यबलविक्रमाः ते चापि युयुधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रा शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्तो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघनाः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रो जगद्व्याप्तं तत्प्रमाणै महासुरैः शक्त्या जघना कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्व एवाहनत् पृथक् मातृः कोपसमाविष्णो रक्तबीजो महासुरः तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुविः पपातयो वै रक्तौघस्तानासञ्चितसोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तामासीत्ततो देव भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरम् उवाच काळीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणो तदत्पन्नानान् महासुरान् एवमेषा क्षयं दैत्यः क्षेणरक्तो गमिष्यति भक्त्या मानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा त्वां ततो देवी शूलेनाभिजघनातम् मुखेन काली जागृहे रक्तबीजस्य शोणितं ततो सा वा जघनाथा गदया तत्र चण्डिकाम् न चास्य वेदानां चक्रे गदातातोल्लिप्कामपि तस्य हतस्य देहात्तु बहुशुस्राव शोणितम् यतस्ततस्तत्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गतायोऽस्य रक्तपातान् महासुराः तां चाखादाध चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्वृष्णिभिः जघना रक्तबीजन्तं चामुण्डा पीतशोणितं सपपातमहीवृष्टे शस्त्रसङ्घसमाहतः
नीरक्तच्च महीपाला रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रीदशा नृपा तेषां मातृगणो जातो ननार्तशृङ्गमदोद्धतः स्वस्ति स्त्री मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः समाप्तम्। आहुति ॐ जयन्ती सांगायै सशक्तिकायै सपरिवारायै सवाहनायै रक्ताक्षै अष्टमातृसहितायै महा आहुतिं समर्पयामि। नमः स्वाहा।